माय माऊली नमस्कार. त्रिवेणी ओवी जागर सणवार उत्सव उपक्रमात आपण गीता जयंती निमित्त श्रीमद भगवद्गीता 18 अध्यायीचे सर्व मिळून पारायण करणार आहोत. त्यामध्ये आज आपण पहिला अध्याय अर्जुन विषाद योग आपण पठण करूया. अध्याय पहिला. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषाद योगः. धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवा चैव किम कुर्वत संजय. संजय उवाच दृष्ट्वा तु पाण्डवानेकं यूढं दुर्योधनस्ततः आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतं पाण्डुपुत्राणां आचार्य महतीं चमुं यूढां द्रुपदपुत्रेण तव शिष्येन धीमता. अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटश्च द्रौपदश्च महारथाः दुष्टकेतुश्च केतानो काशीराजश्च वीर्यवान् कुरुजित्कुन्तिभोजश्च शैवश्च नरपुङ्गवाः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाय तान् निबोधद्योत्तमः. नायका मम सैन्यस्य संज्ञार्थ तान् बिब्रवीमि ते. भवान् भीष्मश्च ते कर्णश्च कृपश्च समितेञ्जयाः अश्वत्थामा विकर्णश्च सौमदत्ति च तथैव च. अनन्येव च बहवः शूरा मदर्थं त्यक्तजीवितः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्. अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. तस्य सञ्जनयन् हर्ष कुरु वृद्धपितामहः सिंहनादं विनद्दच्चै शङ्खं दद्मो प्रतापवान् ततः शङ्का च भैर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलोऽभवत्. ततः श्वेतैर्हयर्युक्ते महति सैन्दने स्थितौ माधवा पाण्डवश्चैव दिव्यौ शङ्खप्रदम्नतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः प्रौढं दद्मो महाशङ्खं भीमकर्मरुकोदराः. अनन्तं विजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषमणिकपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः धृष्टद्युम्नो विराटश्च सात्यकीश चापरायताः द्रौपदेयाश्च सर्वेश पृथ्वीपतेः सौभद्रश्च महाबाहु शङ्खान् दद्म पृथक् पृथक्. सघोषो धार्तराष्ट्राणां हृदयानि युदारयत् नभश्च पृथ्वीश्चैव तुमुलो युनुनादयम्. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजाः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेश तथा वाक्यमिदमाह महीपतेः. अर्जुन उवाच
सेनयोरुदवर्मध्ये रथं स्थापमेच्युतः यावदेता निरीक्षं योद्धुकामानवस्थितान् कैर्मया स योद्धव्य अस्मिन् रणसमुद्यमे यस्य मानानवेक्षं य एतत्र समागताः धृतराष्ट्रस्य दुर्बुद्धिर्युद्धप्रिये चिकीर्षवाः। संजय उवाच एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमः भीष्मद्रोण प्रमुखताः सर्वेषां च महीक्षिताम् उवाच पार्थ पैशैतान् समवेतान् कुरुनीतिः तत्र पश्यासितान् पार्थ पितॄनाथ पितामहान् आचार्यान् मातुलान् भर्तॄन् पुत्रान् पौत्रान् सखिस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य च कौन्तेय सर्वान् बन्धुनवस्थितान् कृपया परमाविष्टो विषीदीन निदं ब्रवीत्। अर्जुन उवाच दृष्टमेवं स्वजनं कृष्ण योत्सं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुच्यते वेपतुश्च शरीरे मे रोम हर्षश्च जायते गाण्डीवं संस्तते अस्तान् त्वक्चैव परिदह्यते न च शक्नुमस्तानुं भ्रमतीव च मे मनाः निमित्तानि च पश्यामि विपरीतानि केशव न च स्त्रियान् पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थं काङ्क्षितं नो राज्यं भोगा सुखानि च त इमे अवस्था युद्धे प्राणस्त्यक्ता धनानि च आचार्य पितरः पुत्रस्तथैव च पितामहः मातुलः श्वशुरः पौत्रः शाला सम्भविनस्ततः हन्तान्न हन्तुमिच्छामि गन्तोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृतेः निरुद्य धातराष्ट्रान्न का प्रीतिशाज्य जनार्दन पापमेवास्त्रहेदस्मान् हतयित्वा नातताणिनाः तस्मान्नार वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं विकतं हत्वा सुखिनः श्याममाधव यद्यपेतेन पश्यन्ति लोभोपहतचेतसाः कुलक्षय कृतं दोषं मित्रद्रोह च पातकम् कथञ्चनेयमस्माभिः पापादस्मान् निवर्तितुं कुलं क्षय कृतं दोषं प्रपश्यत् वीरजनार्दनः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नान् धर्मोऽभिभवत्युतः अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्टा सुवार्ष्णेय जायते वर्णसङ्करः संकरो नरकाच्चैव कुलज्ञानां कुलश्च च पतन्ति पितरो हेषां लुप्तं पिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्सादेते जातिधर्मः कुलधर्मा च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति त्योनुशुश्रुमः अहो महत्पापं कर्तुं व्यवस्थिता वयं
येदराज्य सुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकार शस्त्रं शस्त्रपानयाः धातृराष्ट्रान्द्रणे अंसुत तन्मे क्षमतरं भवेत्। संजय उवाच एवमुक्तार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोक स विघ्नमानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः समाप्त। शुभं भवतु। सुगुल